पञ्चसप्ततितमः सर्गः। वैष्णवधनुः प्रशंसा। रामदाशरथे वीरवीर्यन्ते श्रूयतेऽद्भुतं धनुषोभेदनं चैव निखिलेन मया श्रुतं तदद्भुतमचिन्त्यं च भेदनं धनुषस्त्वया तच्छ्रुत्वामहमनुप्राप्तो धनुर्गृह्य परं शुभं तदहं घोरसङ्काशं जामदग्न्यं महद्धनुः पूरयस्व शरेणैव स्वबलं दर्शयस्व मे तदिदन्ते बलं दृष्ट्वा धनुषोऽस्य प्रपूरणे द्वन्द्वयुद्धं प्रदास्यामि वीर्यश्लाघ्यमहं तव तस्य तद्वचनं श्रुत्वा राजा दशरथस्तदा विषण्णवदनो दीनः प्राञ्जलिर्वाक्यमब्रवीत् क्षत्ररोषात् प्रशान्तस्त्वं ब्राह्मणश्च महायशाः बालानां मम पुत्राणामभयं दातुमर्हसि भार्गवाणां कुले जातस्वाध्यायव्रतशालिनां सहस्राक्षेपतिज्ञाय शस्त्रं निक्षिप्तवानसि सत्वं धर्मपरो भूत्वा काश्यपाय वसुन्धरां तत्त्वा वनमुपागम्य महेन्द्रकृतकेतनः माम सर्वविनाशाय सम्प्राप्तस्त्वं महामुने न चैकस्मिन् हते रामे सर्वे जीवामहे वयं ब्रुवत्येवं दशरथे जामदग्न्यः प्रतापवान् अनादृत्येव तद्वाक्यं राममेवाभ्यभाषत इमे द्वे धनुषी श्रेष्ठे दिव्ये लोकाभिविश्रुते दृढे बलवती मुख्ये सुकृते विश्वकर्मणा अतिसृष्टं सुरैरेकं त्र्यम्बकाय युत्सवे त्रिपुरघ्नरश्रेष्ठभक्तं काकुत्स्थयत्वया इदं द्वितीयं दुर्धर्षं विष्णोर्दत्तं सुरोत्तमैः तदिदं वैष्णवं रामधनुः परपुरञ्जयं समानसारं काकुत्स्थरौद्रेण धनुषा त्विदं तदा तु देवताः सर्वाः पृच्छन्ति स्म पितामहं श्रीतिकण्ठस्य विष्णोश्च बलाबलिनिरीक्षया अभिप्रायन्तु विज्ञाय देवतानां पितामहः विरोधं जनयामास तयोः सत्त्वपरीक्षया विरोधे च महद्युद्धमभवद्रोमहर्षणं शिथिकण्ठस्य विष्णोश्च परस्परजयेषिणोः तदा च जृम्भितं शैवं धनुर्भीमपराक्रमं हुङ्कारेण महादेवस्तम्भितोऽथ त्रिलोचनः देवैस्तदा समागम्य सृष्टिसङ्गैः सचारणैः याचितो प्रशमं तत्र जग्मुतुस्थौ सुरोत्तमौ जृम्भितं तद्धनु दृष्ट्वा शैवं विष्णुपराक्रमैः अधिकं मे निरे विष्णुं देवाः सर्षिगणास्तथा धनुरुद्रस्तु संक्रुद्धो विदेहेषु महायशाः देवराजस्य राजर्षेर्ददौ हस्ते ससायकम् इदं च वैष्णवं रामधनुः परपुरञ्जयं ऋचीके भार्गवे प्रादाद्विष्णुः सन्न्यासमुत्तमं ऋचीकस्तु महातेजा पुत्रस्याप्रतिकर्मणः पितुर्मम ददौ दिव्यं जमदग्नेर्महात्मनः न्यस्त्यशस्त्रे पितरिमे तपोबलसमन्विते अर्जुनो विदधे मृत्युं प्राकृतां बुद्धिमास्थितः वधमप्रतिरूपं तु पितुः श्रुत्वा सुदारुणं क्षत्रमुच्छादयन् रोषाज्जातं जातमनेकषः पृथिवीं चाखिलां प्राप्य काशपाय महात्मने यज्ञस्यान्ते तदा रामदक्षिणां पुण्यकर्मणो दत्त्वा महेन्द्रनिलयस्तपोबलसमन्वितः तदिदं वैष्णवं राम पितृपैतामहं महत् क्षत्रधर्मं पुरस्कृत्य गृह्णीष्व धनुरुत्तमं योजयस्व धनुश्रेष्ठे शरं परपुरञ्जयं यदि शक्नोषि काकुत्स्थद्वन्द्वं दास्यामि ते ततः इत्यार्षे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रकायां संहितायां बालकाण्डे वैष्णवधनुः प्रशंसा नाम पञ्चसप्ततितमः सर्गः।